मद्भृत्यैस्तैर्सद्वृत्तैर्धर्मतः पाल्यते न वा न जानेषा प्रधानो मे शूरहस्ते सदा मदः मम वैरिव संयातः तान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेत्य कुर्वन्त्यन्यमहीकृताम् असम्यग्यशीलैस्तैः कुर्वन्ति सततं व्ययम् सञ्चितः सोऽतिदुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः सपृष्टस्तेन तस्त्वं भो हेतुश्चागमनेऽत्र कः ससुत इव तस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच शिवं वैश्यः तिस्रयावनतो नृपम् वैश्य उवाच समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभाद साधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनम् वनमभ्यागतो दुःखे निरस्तश्चात्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकाम्